दिव्याय जन्मने स्वाद्रेन्द्राय स्वावीतुनाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागं अराप्यः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो यो नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणात् द्वादशादित्याः नारायणः शिवश्च नारायणः शक्रश्च नारायणः पृथिव्यौ च नारायणः भागश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च गन्धर्वाराधुरादर्शानित्यपुष्टाङ्गम् मे त्रयस्त्रिविंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रथमश्च विगश्च ऋतुश्च शुभश्च मूर्धा च व्यष्टिः शान्त्यायनः शान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च ऋषगुंशिषशिष्ये देव सूक्तवाच प्रतिवीमातर्माहिगुंसे मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुवदें देवेभ्यो वाचमद्यासगुंशुश्रूषेण्याम् मनुष्येभ्यस्तं वा देवावन्तु शोभायै पितरो नु वदन्तु विष्णो रत्सस्य नागिनः सुरभिनो मुखाकर्तु प्रणायुगुं शितारिषति ॐ कामधे नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रवदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः शुक्रमसि ज्योतिरसि तेजोसि देवो वस्तवितो पुरा तच्चित्रेण पवित्रेण वसु सूर्यस्य रश्मिभिः घोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः नमः रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्खाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यः नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च मधुवातारुताय ते मधुक्षरन्ति सिन्धवः।